शिवाष्टोत्तरशतनाम स्तोत्रम्। शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः, वामदेवो विरूपाक्षः कपर्दीनीललोहितः, शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः, शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः, भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः, उग्रः कपाली कामारी रन्धकासुरसूदनः, गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः, भीमः परशुहस्तश्च मृगपाणिर्जटाधरः, कैलासवासी कवची कठोरस्त्रिपुरान्तकः, वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः, सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः, सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः, हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः, विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः, हिरण्यरेता दुर्धर्षो गिरीशो नघः, भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः, कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः, मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः, व्योमकेशो महासेन जनकश्चारुविक्रमः, रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः, अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः, शाश्वतः खण्डपरशूरजः पाशविमोचनः, मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः, पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः, भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात्, अपवर्गप्रदोष्णन्तस्तारकः परमेश्वरः, शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः, वामदेवो विरूपाक्षः कपर्दीनीललोहितः, शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः, शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः, भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः, उग्रः कपाली कामारी रन्धकासुरसूदनः, गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः, भीमः परशुहस्तश्च मृगपाणिर्जटाधरः, कैलासवासी कवची कठोरस्त्रिपुरान्तकः, वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः, सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः, सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः, हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः, विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः, हिरण्यरेता दुर्धर्षो गिरीशो नघः, भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः, कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः, मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः, व्योमकेशो महासेन जनकश्चारुविक्रमः, रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः, अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः, शाश्वतः खण्डपरशूरजः पाशविमोचनः, मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः, पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः, भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात्,
अपवर्गप्रदोष्णन्तस्तारकः परमेश्वरः शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोष्णन्तस्तारकः परमेश्वरः शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात्
अपवर्गप्रदोषनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोषनन्तस्तारकः परमेश्वरः शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दीनीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेशः शितिकण्ठः शिवाप्रियः उग्रः कपाली कामारी रन्धकासुरसूदनः गङ्गाधरो ललाटाक्षः कालकालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्की वृषभारूढो भस्मोद्धूलितविग्रहः सामविप्रः स्वरमयस्त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो नघः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासाः पुरारार्तिर्भगवान् प्रमथाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्थाणु रहिर्बुध्न्यो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशूरजः पाशविमोचनः मृडः पशुपतिर्देवो महादेवोऽव्ययो हरिः पूषदन्तभिदग्ध्यग्रो दक्षाध्वरहरो हरः भगनेत्रभिदव्यक्तः सहस्राक्षः सहस्रपात्
अपवर्गप्रदोष्णन्तस्तारकः परमेश्वरः।